पदये नमो नमो हरिकेशायोपवीतिरे पुष्पाणां पदये नमो नमो भवत्यहेत्यै जगदां पदये नमो नमो रुद्राय ददामिने क्षेत्राणां पदये नमो नमो सोदाय हत्यागवनानां पदये नमो नमो रोहितायस्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भवन्तये वाणिविश्रुता औषधीनां पदये नमो नमः उच्चे घोषाय गन्धयते पदीनां पदये नमो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय श्रीकण्ठाय च नमो कमत्थिने दलिप्तकेशाय च नमो सहस्राक्षाय सततन्वरे च नमो गिरिशाय शिवपुष्टाय च नमो मीडुष्टमाय चेषुमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय संवृद्धने च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हर्यसे च नमो वृक्षे